ओम श्री गणेशाय नमः। ओम भद्रम कर्णभिरिति शांतिः। हरि ओम। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवउत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्ददुतीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्म, त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुव सुवरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम्, अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्, एतत्त्व मनुस्वरूपं, गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारस्यान्तरूपम्, बिन्दुररुत्तरूपम्, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या, गणकर्षिः, निच्छृद्गायत्री छन्दः, श्री महागणपतिर्देवता। ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुंशं धारिणम्, अभयं वरदं हस्तैर्विभ्राणं मूषकध्वजं, रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्ध अनुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्त अनुकंपनं देवं जगत्कारणमचुत्तं, आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात्परम्। एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। नमो व्रातपतये, नमो गणपतये, नमः प्रथमपतये, नमस्ते स्तु लंबोदराय, एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीर्षो योधीते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वतः सुखमेधते, स पञ्चमापातकोपपातकात् प्रमुच्यते, सायमधियानो दिवसकृतं पापं नाशयति, प्रातरधियानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो पापो भवति, धर्म अर्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं, यो यदि मोहाध्यासति स पापीयान् भवति, सहस्रावर्तनाद्यं यं कामधीते तं तमनेन साधयेत्, अनेन गणपतमभिषञ्चति स वाग्मी भवति, चतुर्थ्यामनश्नं जपति स विद्यावान् भवति। इति अथर्वणवाक्यं। ब्रह्मादि आचरणं विद्यात् न बिभेति कदाचनेति,
यो दुर्वाङ्कुर्यैर्यजति स वैष्णवनोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्रह्माणां सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे मारद्यां प्रतिमा संनिधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वद्विद् भवति स सर्वद्विद् भवति य एवं वेद ओम भद्रं कर्णभिरिति शान्तिः इति श्री गणपत्यथर्वशीर्ष।